श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने, कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्योवाच भगवन् देवदेवेश लोकानुग्रहकारकः, इदानीं स्तोत्रमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा, वदैतद्विधिवद्येव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि, नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं, यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नरः, तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते, इदं कवचमज्ञात्वा यो जपेत् गणनायकं, न च सिद्धिमाप्नोति मूढो वर्षतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः, तथेदं कवचं देवी दुर्लभं भुवि मानवै। गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित्, तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः, त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये, सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं, पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं, शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं, देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु, फालं पातु गजाननः, नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः, मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः, वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः, हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिं रुदरं मे महोदरः, नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः, उरु मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटी प्रियः, चरणो दुर्जयः पातु साङ्गं गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः, दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक, आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः, प्रतीच्यासिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्या सर्वसिद्धीशो ईशान्यामीशनन्दनः, ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः,
रात्रौ पातु गणक्रीणौ सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीणो
दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटिप्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिशो वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्या सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धिशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति
मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटी प्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यासिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणकृणो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं
ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटिप्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्या सिद्धिदः पातु
वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धिशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडौ सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्यविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः
नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटिप्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिशो वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्या सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धिशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणकृणो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति त्रिकालमेककालं वा
ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटी प्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राप्चां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यासिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणकृणो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः
सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति हि त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटिप्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिशो
वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यासिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धिशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं
शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जटी प्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिशो वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्या सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धिशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणकृणो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च।
ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नः प्रभवन्ति हि त्रिकालमेककालं वा ये पठन्ति सदा नरः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवै गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरूढसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलो गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणकृणो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिं रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः उरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फो मे धुर्जति प्रियः चरणो दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राप्तां रक्षतु मा नित्यं चिन्तामणिविनायक आग्रेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यासिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्या सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणकृणो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहादारान् पुत्रान् पौत्रां सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी
प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभं मनोरथं ततं प्राप्नोति सकलं षण्मासान्नत्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धित्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघै कदाचिदपि कुत्रचित् भुर्जे लिखित्वा विधिव धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयन्महेशानि न विघ्नोरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्रीरुद्रयामले पार्वती परमेश्वर संवादे एकाक्षर गणपति कवचं सम्पूर्णम्।